श्रीहरिमीडे श्रीहरिस्तुतिः स्तोष्ये भक्त्या विष्णुमनादिं जगदादिं यस्मिन्नेतत् संसृतिचक्रं भ्रमतीर्थं यस्मिन् दृष्टे नश्यति तत् संसृतिचक्रं तं संसारध्वान्तविनाशं हरिमीडे यस्यैकांशादिद्धमशेषं जगदेतत् प्रादुर्भूतं येन पिनद्धं पुनरिद्धं येन व्याप्तं येन विबुद्धं सुखदुःखैः तं संसारध्वान्तविनाशं हरिमीडे सर्वज्ञो यो यश्च हि सर्वः सकलो यो यश्चानन्दोऽनन्तगुणो यो गुणधामा यश्चाव्यक्तो व्यस्तसमस्तः सदसद्यः तं संसारध्वान्तविनाशं हरिमीडे यस्मादन्यन्नास्त्यपि नैदं परमार्थं दृश्यादन्यो निर्विषयज्ञानमयत्वात् ज्ञातृज्ञानज्ञेयविहीनोऽपि सदाज्ञः तं संसारध्वान्तविनाशं हरिमीडे आचारेभ्यो लब्धसुसूक्ष्माच्युततत्त्वा वैराग्येणाभ्यासबलाच्चैव दृढिम्ना भक्त्यैकाग्र्यध्यानपरायं विदुरीशं तं संसारध्वान्तविनाशं हरिमीडे प्राणानायं योमिति चित्तं हृदि रुद्ध्वा नान्यत् स्मृत्वा तत्पुनरत्रैव विलाप्य क्षीणे चित्ते भादृशिरस्मीति विदुर्यं तं संसारध्वान्तविनाशं हरिमीडे यं ब्रह्माख्यं देवमनन्यं परिपूर्णं हृस्थं भक्तैर्लभ्यमजं सूक्ष्ममतर्क्यं ध्यात्वात्मस्थं ब्रह्मविदोऽयं विदुरीशं तं संसारध्वान्तविनाशं हरिमीडे भावातीतं स्वात्मविकासात्मविबोधं ज्ञेयातीतं ज्ञानमयं ह्युपलभ्य भावग्राह्यानन्दमनन्यं च विदुर्यं तं संसारध्वान्तविनाशं हरिमीडे यद्यद्वेद्यं वस्तु सतत्वं विषयाख्यं तत्तद्ब्रह्मेवेति विदित्वा तदहं च ध्यायन्त्येवं यं सनकाद्या मुनयोजं तं संसारध्वान्तविनाशं हरिमीडे यद्यद्वेद्यं तत्तदहं नेति विहाय स्यात्मज्योति ज्ञानमयानन्दमवाप्य तस्मिन्नस्मीत्यात्मविदोऽयं विदुरीशं तं संसारध्वान्तविनाशं हरिमीडे हित्वा हित्वा दृश्यमशेषं सविकल्पं मत्वासिष्टं भादृशिमात्रं गगनाभं त्यक्त्वा देहं यं प्रविशन्त्यच्युतभक्ताः तं संसारध्वान्तविनाशं हरिमीडे सर्वत्रास्ते सर्वशरीरी न च सर्वः सर्वं वेत्यैवेह नयं वेत्ति च सर्वः सर्वत्रान्तर्यामित येद्धिं यमयन् यः तं संसारध्वान्तविनाशं हरिमीडे सर्वं दृष्ट्वा स्वात्मनि युक्ता जगदेतत् दृष्ट्वात्मानं चैवमजं सर्वजनेषु सर्वात्मैकोऽस्मीति विदुर्यं जनहृस्थं तं संसारध्वान्तविनाशं हरिमीडे सर्वत्रैकः पश्यति जिघ्रत्यथ भुङ्क्ते स्प्रष्टा श्रोता बुध्यति चेत्याहुरिमं यं साक्षी चास्ते कर्तृषु पश्यन्निति चान्ये तं संसारध्वान्तविनाशं हरिमीडे पश्यन् शृण्वन्नत्र विजानन् रसयन् संजिघ्रन् बिभ्रद्देहमिमं जीवितयेत्थम् इत्यात्मानं यं विदुरीशं विषयज्ञं तं संसारध्वान्तविनाशं हरिमीडे जाग्रद्दृष्ट्वा स्थूलपदार्थानथ मायां
दृष्ट्वा स्वप्नेधापि सुषुप्तौ सुखनिद्राम् इत्यात्मानं वीक्ष्य मुदास्ते चतुरीये तं संसारध्वान्तविनाशं हरिमीडे पश्यन् शुद्धोऽप्यक्षर एको गुणभेदान् नानाकारात् स्फाटिकवद्भाति विचित्रः भिन्नश्चिन्नश्चायमजः कर्मफलैर्यः तं संसारध्वान्तविनाशं हरिमीडे ब्रह्मा विष्णो रुद्रहुताशौ रविचन्द्राविन्द्रो वायुः यक्ष इतीद्धं परिकल्प्य एकं सन्तं यं बहुधाहुर्मतिभेदात् तं संसारध्वान्तविनाशं हरिमीडे सत्यं ज्ञानं शुद्धमनन्तं व्यतिरिक्तं शान्तं गूढं निष्कलमानन्दमनन्यम् इत्याहादौ यं वरुणो भृगवेजं तं संसारध्वान्तविनाशं हरिमीडे कोशानेतान् पञ्चरसादीनतिहाय ब्रह्मास्मीति स्वात्मनि निश्चित्य दृशिस्थं पित्राशिष्टो वेदभृगुर्यं यजुरन्ते तं संसारध्वान्तविनाशं हरिमीडे येनाविष्टो यस्वि च शक्या यदधीनः क्षेत्रज्ञोऽयं कारयिता जन्तुषु कर्तुः कर्ता भोक्तात्मात्र हि यच्छत्यधिरूढः तं संसारध्वान्तविनाशं हरिमीडे सृष्ट्वा सर्वं स्वात्मतये वेत्थमतर्क्यं व्याप्याधान्तः कृत्स्नमिदं सृष्टमशेषम् सत्यत्यच्छाभूत् परमात्मा स य एकः तं संसारध्वान्तविनाशं हरिमीडे वेदान्तैश्चाध्यात्मिकशास्त्रैश्च पुराणैः शास्त्रैश्चान्यैः सात्वततन्त्रैश्च यमीशं दृष्ट्वा धान्तश्चेतसि बुद्ध्वा विविसूर्यं तं संसारध्वान्तविनाशं हरिमीडे श्रद्धाभक्तिध्यानसमाध्यैर्यतमानैर्जातुं शक्यो देव इहैवाशु य ईशः दुर्विज्ञेयो जन्मशतैश्चापि विनातैः तं संसारध्वान्तविनाशं हरिमीडे यस्यातर्क्यं स्वात्मविभूतेः परमार्थं सर्वं खल्वित्यत्र निरुक्तं श्रुतिविद्भिः तज्जादित्वाद्यद्धितरङ्गाभमभिन्नं तं संसारध्वान्तविनाशं हरिमीडे दृष्ट्वा गीता स्वक्षरतत्त्वं विधिनाजं भक्त्या गुर्व्यालभ्य हृदि स्थं दृशिमात्रं ध्यात्वा तस्मिन्नस्म्यहमित्यत्र विदुर्यं तं संसारध्वान्तविनाशं हरिमीडे क्षेत्रज्ञत्वं प्राप्य विभुः पञ्चमुखैर्यो भुङ्क्तेजस्रं भोग्यपदार्थान् प्रकृतिस्थः क्षेत्रे क्षेत्रेऽप्स्विन्दुवदेको बहुधास्ते तं संसारध्वान्तविनाशं हरिमीडे युक्त्यालोड्यव्यासवचांस्यत्र हि लभ्यः क्षेत्रक्षेत्रज्ञान्तरविद्भिः पुरुषाख्यः योऽहं सोऽसौ सोऽस्म्यहमेवेति विदुर्यं तं संसारध्वान्तविनाशं हरिमीडे एकीकृत्यानेकशरीरस्थमिमं यं विज्ञायेहैव स एवासु भवन्ति यस्मिन् लीनानेह पुनर्जन्म लभन्ते तं संसारध्वान्तविनाशं हरिमीडे द्वन्द्वैकत्वं यच्च मधु ब्राह्मणवाक्यैः कृत्वा शक्रोपासनमासाद्य विभूत्या योऽसौ सोऽहं सोऽस्म्यहमेवेति विदुर्यं तं संसारध्वान्तविनाशं हरिमीडे योऽयं देहे चेष्टयितान्तःकरणास्थः सूर्ये चासौ तापयिता सोऽस्म्यहमेव
इत्यात्मैकत्वोपासनयायं विदुरीशं तं संसारध्वान्तविनाशं हरिमीडे विज्ञानांशो यस्य सतः शक्त्यधिरूढो बुद्धिर्बुध्यत्यत्र बहिर्बोध्यपदार्थान् नैवान्तस्थं बुध्यति यं बोधयितारं तं संसारध्वान्तविनाशं हरिमीडे कोऽयं देहे देव इतीत्थं सुविचार्य ज्ञाता श्रोता मन्तयिता चैव हि देवः इत्यालोच्य ज्ञांस इहास्मीति विदुर्यं तं संसारध्वान्तविनाशं हरिमीडे को ह्येवान्यादात्मनि न स्यादयमेष ह्येवानन्दः प्राणिति चापानिति चेति इत्यस्तित्वं वक्त्युपपत्या श्रुतिरेषा तं संसारध्वान्तविनाशं हरिमीडे प्राणोपाहं वाक्श्रवणादीनि मनो वा बुद्धिर्वाहं यस्तवुताहोऽपि समस्तः इत्यालोच्य ज्ञप्तिरिहास्मीति विदुर्यं तं संसारध्वान्तविनाशं हरिमीडे नाहं प्राणो नैव शरीरं न मनोहं नाहं बुद्धिर्नाहमहङ्कारधियौ च योऽत्र ज्ञांसोऽस्म्यहमेवेति विदुर्यं तं संसारध्वान्तविनाशं हरिमीडे सत्तामात्रं केवलविज्ञानमजं सत् सूक्ष्मं नित्यं तत्त्वमसीत्यात्मसुताय साम्नामन्ते प्राहपितायं विभुमाद्यं तं संसारध्वान्तविनाशं हरिमीडे मूर्तामूर्ते पूर्वमपोह्य समाधौ दृश्यं सर्वं नेति च नेतीति विहाय चैतन्यांशे स्वात्मनि सन्तं च विदुर्यं तं संसारध्वान्तविनाशं हरिमीडे ओतप्रोतं यत्र च सर्वं गगनान्तं यो स्थूलानण्वादिषु स्थिरोऽक्षरसंज्ञः ज्ञातातोऽन्यो नेत्युपलभ्यो न च वेद्यः तं संसारध्वान्तविनाशं हरिमीडे तावत् सर्वं सत्यमिवा भाति यदेतत् यावत् सोऽस्मीत्यात्मनि योऽज्ञो न हि दृष्टः दृष्टे यस्मिन् सर्वमसत्यं भवतीदं तं संसारध्वान्तविनाशं हरिमीडे रागामुक्तं लोकयुतं हेमयधास्ना योगाष्टाङ्गैरुज्ज्वलितज्ञानमयाग्नौ दग्ध्वात्मानं यं परिशिष्टं च विदुर्यं तं संसारध्वान्तविनाशं हरिमीडे यं विज्ञानज्योतिषमाद्यं सुनिभां तं हृद्यर्केन्द्वग्न्योक समीड्यं तटिदाभं भक्त्याराध्येहैव विसन्त्यात्मनि सन्तं तं संसारध्वान्तविनाशं हरिमीडे पायाद्भक्तं स्वात्मनि सन्तं पुरुषं यः भक्त्या स्तौतीत्याङ्गिरसं विष्णुरिमं माम् इत्यात्मानं स्वात्मनि संहृत्य सदैकः तं संसारध्वान्तविनाशं हरिमीडे इत्थं स्तोत्रं भक्तजनेड्यं भवभीतिध्वां तार्काभं भगवत्पादीयमियं यः विष्णोर्लोकं पठति शृणोति व्रजति ज्ञो ज्ञानं ज्ञेयं स्वात्मनि चाप्नोति मनुष्यः इति श्रीमदादिशङ्कराचार्य विरचिता हरिस्तुतिः।